बन्धुस्नेहं विजज्ञां तव हि करुणया त्वय्युपावेशितात्मा सर्वं त्यक्त्वा चरेयं सकलं जगद्वीक्ष्य मायाविलासम् नानात्वाद्भ्रान्तिजन्यात् सति खलु गुणदोषावबोधे विनिर्वा या सेधो वा कथं तौ त्वयि निहितमतेर्वीतवैषम्यबुद्धेः क्षुतृष्णारोपमात्रे सततकृतलियो जन्तवश्चञ्चनन्ताः तेभ्यो विज्ञानवत्वात् पुरुष इह वरस्त्वज्जनिर्दुर्लभैव तत्राप्यात्मात्मनश्चासुहृदविचरपुर्यस्त्वयिन्यस्तचेताः तापोच्छित्तेरुपायं स्मरति स हि सुहृत्स्वात्मवैरी ततोऽन्यः त्वत्कारुण्ये प्रवृत्ते क इव न हि गुरुर्लोकवृत्तेऽपि भूमन् सर्वाक्रान्तापि भूमिर्न हि चर्यततश्चक्षमां शिक्षयेयम् गृह्णीयामि स तद्विषयपरिचयेऽप्य प्रसक्तिं समीरात् व्याप्तत्वं चात्मनो मे गगनगुरुवशाद्भातु निर्लेपता च स्वच्छस्यां पावनोऽहं मधुर उदकवद्वन्यवन्मास्मगृह्णाम् सर्वान्नीनोऽपि दोषं तर्षुतमिमां सर्वभूतेष्वेयाम् पुष्टिर्नष्टिकलानां शशिनैव तनोर्नात्मनोऽस्तीति विद्यां तोयादिव्यस्तमार्ताण्डवदपि च तनुष्वेकत्वां त्वत्प्रसादात् स्नेहाद्व्याधात्तपुत्रप्रणयमुदकपोतायितो मास्मभुवम् प्राप्तं प्राश्नन् सहेयक्षुरमपि शयुवत्सिन्धुवत्स्यामगाधः मापप्तं योषिदादौ शिखिनि शर्ववद्भृङ्गवत्सारभागे भूयासं किन्तु तद्वद्धनचयनवशान्माहमीश प्रणेशम् मा भध्यासं तरुण्या गज इव वशया नार्जयेयं धनौगम् हर्तान्यस्थं हि माध्वी हरैव मृगवन्मामुहं रोम्यगीतैः नात्यासज्जेय भोज्ये जशैव बलिषे पिङ्गलावन्निराशः सुप्यां भर्तव्ययोगात् कुररैव विभो सामिषोऽन्यैर्न हन्यैः वर्तेयत्यक्तमानः सुखमतिशिशुवन्निष्ठायश्चरेयम् कन्याया एकशेषो वरयैव विभो वर्जितान्योन्यघोषः त्वच्चित्तो नावबुद्धये परमसुत्कृतिवक्ष्माबुधायानघोषम् गेहेष्वन्यप्रणीतेष्वहिरिव योऽसान्युन्दुरोर्मन्दिरेषु त्वय्येव त्वत्कृतं त्वं क्षपयसि जगदि चूर्णनाभात् प्रतीयाम् त्वच्चिन्ता त्वत्स्वरूपं कुरुते च दृढं शिक्षयेते चकारात् विद्भस्मात्मा च देहो भवति गुरुवरो यो विवेकं विरक्तिं धत्ते सञ्चिन्त्यमानो मम तु बहुरुजा पीडितोऽयं विशेषात् हि मे देहमोहं त्यज पवनपुराधीशयत्रेमहेतो के हे वित्ते कलत्रादिशितविवसितास्त्वत्पदं विस्मरन्ति सोऽयं वन्येषु नो वा परमः परतः साम्प्रतं चाक्षिकर्ण त्वग्जिह्वाद्याविकस्थं च वशमतैः कोऽपि न त्वत्पराब्जे दुर्वारो देहमोहो यदि पुनरधुना तर्ह्यनि शेषरोगान् हृत्वा भक्तिं द्रढिष्ठां कुरु तव पदपङ्केरुहे पङ्कजाक्ष नूनं नाना भवान्ते समधिगरममुं मुक्तिदं विप्रदेहम् क्षुद्रे हा हन्त मामाक्षिपविषयरसे पाहि मां मारुते च